हाँ वद। हाँ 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 तिष्ठ तिष्ठ। किम् एतत्? द्विवारं रणिता मया द्वारघण्टा। एवं प्रायः उपहता स्यात्। निमिषद्वयेन विलम्बेन अपि विनष्टम् एतत् अपूपम्। निमिषद्वयेन किं किं न भवति। संपूर्ण मनुष्यदेहो भस्मी भविष्यति निमिषद्वये। अपि आवश्यकम्? येन केनापि प्रकारेण नियतिं सुगन्धीकर्तुं नैवं शक्यं किल। अस्तु एषा वेला। अहमपि सज्जी भवामि। अवने, त्वया कदापि अस्मेः जन्मदिनं विस्मृतं वा? किम्? अव्यापदिष्यत् सा मां। पूर्वं सर्वं तातैव करोति स्म, किन्तु 6-7 वर्षादारभ्य माता सह अहमेव करोमि सर्वं। तस्यै अतीव रोचते ननु विस्मितिः। मम माता अपि मम जन्मदिनम् अनेन प्रकारेण करोति स्म। जानाम्यहम्। अदिति, क्षमस्व। अय्यौने, किं करोषि एतत्? हाँ, चल उत्तिष्ठ। शीघ्रं सिद्धा भव। चल चल। आम्। विशेषदिनः एव किल? तत्रापि आप्तैः यदि सः उपस्थितः तर्हि तु हर्षः समाधानं च लभते। तदर्थमेव आगतो किल आवाम्। समुपस्थिता वेला। इदानीम् आगमिष्यति एव सा। परं कथं न आगता? यत् सत्यम् एतदेव परिकल्पितमासीत्। यत् सा 9 वादने गृहं प्रत्यागच्छेत्, आवां च दृष्ट्वा स्तिमिता च भवेत्। 4 वर्षेभ्यः सा पुण्यपत्तने निवसति। अभ्यस्ता स्यात् इदानीम् एकलवासार्थम्। किं जानामि, समाश्वसि हि इदानीम्। तस्याः कृते शक्यमेतत्? नेति प्रतिभाति। ऋते सम्यक् अभविष्यत् किल यदि गतवर्षे एषः दिनः एव न उदितः स्यात्। अस्तु अस्मि। अत्रैव स्यात् भगिनी कुत्रचित् परितः त्वत्समीपे। आदिते, क्षमस्व। ममैव आसीत् एषा योजना। मयैव आनीतः त्वया बसयानेन। अयि अवने, गता सा निशा। गतं न शोच्यम्।